श्रीमद् वाल्मीकिरामायणं युद्धकाण्डं सप्ततितमः सर्गः। नरान्तकं हतं दृष्ट्वा अचुक्रुशुनैरुतशर्भाः, देवान्तकस्त्रीमूर्धा च पौलस्त्यक्षयश्चमोदर। आरुढो मेघसङ्काशं वारणेन्द्रं महोदरः, वालिपुत्रं महावीर्यम् अभिदुद्रावमेघवान्, भ्रातृव्यसनसन्तप्तस्तदा देवान्तको बली। आदाय परिघं घोरम् अङ्गदं समभिद्रवं, रथयादित्यसङ्काशं युक्तं परमवाजिभिः। आस्ताय त्रिशिरा वीरो वालिपुत्रमताभ्यगात्, सत्रिभिर्देवदर्पणैः राक्षसेन्द्रैरभि अभिद्रुतः। वृक्षमुत्पाटयामास महाविटप पङ्गदः, देवान्तकाय तं वीरश्च चिक्षेप सहसाङ्गदः। महावृक्षं महाशाकं शक्रोदीप्तामिवाशनिं, त्रिशिरास्तं प्रचिच्छेद शरैरशीविशोपमैः। सवृक्षं कृत्तमालोक्य उत्पपात तदाङ्गदः, सववर्ष ततो वृक्षान् शलाशकपिकुञ्जर। तान् प्रचिच्छेद संक्रुद्धस्त्रिशिरा निशितैः शरैः, परिघात्रेण न तान् वृक्षां बभञ्च स महोदरः। त्रिशिराश्चाङ्गदं वीरम् अभिदुद्रावसायकैः, गजेन समभिद्रुत्य वालिपुत्रं महोदरः। जगानोरसि संक्रुद्धस्तोमरैर्वज्रसन्निभैः, देवान्तकश्च संक्रुद्धः परिघेन तदाङ्गदम्। उपगम्याभिहत्याशु व्यपचक्राम वेगवान्, सत्रिभिर् नैरुतश्रेष्ठैर् युगपत् समभिद्रुतः। न दिव्यते महातेज वालिपुत्र प्रतापवान्, वेगवान् महावेगं कृत्वा परमदुर्जय। तलेन समभिद्रुत्य जगानास्य महागजं, तस्य तेन प्रहारेण नागराजस्य संयुगे पेततुर्नयने तस्य विननाश स कुञ्जरः। विषाणं चास्य निष्कृत्य वालिपुत्रो महाबलः, देवान्तकमभिर्धृत्य ताडयामास संयुगे। सविह्वलस्तु तेजस्वी वातोद्धृत इव द्रुमः, लाक्षारस सवर्णं च शुश्रावरुधिरं महत्। अताश्वस्य महातेज कृच्छ्राद्देवान्तको बली। आविद्य परिघं वेगादा जगान तदाङ्गदं, परिघापि हतश्चापि वानरेन्द्रात्म जस्तदां। जानुभ्यां पतितो भूमौ पुनरेवोत्पता पपातः, तमुत्पतन्तं त्रिभिर्बाणैरजिह्व अजिग्मगैः। घोरैर्हरिपिते पुत्रं ललाटेऽपि जगानः, ततो गदं परिक्षिप्तं त्रिभिर्नैरुत पुङ्गवैः। हनुमानत विज्ञाय नीलश्चापि प्रतस्ततुः, ततश्चिक्षेप शैलाग्रं नीलस्त्रिशिरसे तदा। तद्रावणसुतो धीमान् बिभेद निशितैः शरैः, तद्बाणशतनिर्भिन्नम् विदारितशिलातलं सविस्फुलिङ्गं सज्वालं निपपात गिरेशिरः। सविजृम्भित मालोक्य हर्षादेवान्तको बली, परिगोणभि दुद्राव मारुतात्मज माहवे। तमापतन्तमुत्पत्य हनुमान् को कपि कुञ्जरः, आजगान तदा मूर्ध्नि वज्रकल्पेन मुष्टिना शिरसि प्राहरद्वीरस्
तदा वायुसुतो बलि नादेन कम्पयश्चैव राक्षसान्त महाकपिः समुष्टि निष्पि निष्पष्टाभि विभिन्नमूर्धा समुष्टि मुष्टिनिष्पष्टा विभिन्नमूर्धा निर्वान्तदन्ताक्षि विलम्बजिह्वा जिह्वः देवान्तको राक्षसराजसूनुर्गतासुरव्यार् सुरव्यां सहसा पपात तस्मिन् हते राक्षसयोधमुख्ये महाबले संयाति देवशत्रौ क्रुद्धस्त्रीशिपस्त्रीशिर्षोनिशितास्त्रमुग्नं ववर्ष नीलोरसि बाणवर्षम् महोदरस्तु संक्रुद्धः कुञ्जरं पर्वतोपमं भूय समधिरुह्यशु मन्दरं रश्मिवानिव ततो बाणमयं वर्षं नीलस्तोपय तोपर्प्यपातय गिरौ वर्षं तटिच्चक्रम् असगर्जन्निवतो यदः ततः शरौ गरै ततशरौ गैरभि वृष्यमाणौ विभिन्नगात्र कपिसैन्यपालः नीलो बभूवात विसृष्टगात्रो विष्टम्बितस्तेन महाबलेन ततस्तु नीलप्रतिलब्धसंज्ञः शैलं समुत्पाट्य सवृक्षखण्डं ततः समुत्पत्य महोग्रवेगौ महोदरं तेन जगानमूर्ध्नि ततः स शैलाभिनिपातभग्नो महोदरस्तेन महाद्वीपेन व्यामोहितो भूमितले गतासु पपातवज्रापि हतो यदाद्रिः पितृव्यं निहतं दृष्ट्वा त्रिशिराश्चापमादत्ते हन्तुमन्तं च संक्रुद्धो विव्याध निशितैः शरैः स वायुसूनः कुपिताश् चक्षेप शिखरं गिरेः त्रिशिरास् तच्छरैस्तीक्ष्णैर् बिभेद बहुधा बली तद्व्यर्थं शिखरं दृष्ट्वा द्रमवर्षं दाता कपिः विससज्जरणे तस्मिन् रावणस्य सुतं प्रति तमापतन्तमाक्रम्य द्रुमवर्षं प्रतापवान् त्रिशिरान्निशितैर्बाणैः चिच्छेद चननाद च हनुमांस्तु समुत्पत्य हयं त्रिशिरसस्तदा विदधारणकैः क्रुद्धो नागेन्द्रं मृगराडिव अथ शक्तिं समासाद्य कालरात्रिमिवान्तकः शिक्षेपानिलपुत्राय त्रिशिरा रावणात्मजः दिवः क्षिप्तामिवोल्कां तां शक्तिं क्षिप्तामसङ्गतां गृहीत्वा हरिशादूलो बभञ्ज चननाद च तां दृष्ट्वा घोरसङ्काशां शक्तिं भग्नां हनुमता प्रहृष्टा वानरगणा विने दुर्जलदा यथा ततः खड्गं समुद्यम्य त्रिशिरा राक्षसोत्तमः निचकान तदा खड्गं वानरेन्द्रस्य वक्षसि खड्गप्रहाराभिहतो हनुमान् मारुतात्मजः आजगान त्रिमूर्धानं तलेनोरसि वीर्यवान् सतलाभिहतस्तेन स्रस्तहस्ताम्बरो भुवि निपपाद महातेजस्त्रिशिरास् त्यक्तचेतनः स तस्य पतत खड्गं तमाच्छिद्य महाकपिः ननादगिरिसङ्काशास् त्रासयन् सर्वराक्षसान्
अमृष्यमाणस्तं घोषम् उत्पपात निशाचरः उत्पत्य च हनूमन्तं ताडयामास मुष्टिनां तेन मुष्टिप्रहारेण संशुक्रोभ महाकपिः कुपितश्च निजग्राह किरीटे राक्षसर्षभम् सतस्य शीशान् यसिनाश्रितेन किरीटजुष्टानि सकुण्डलानि क्रुद्धप्रचिच्छेदसुतो निलस्य त्वष्टुः सुतस्येन शिरांसि शक्रः तान्याय ताक्षाण्यगसन्निभानि प्रदीप्तवैश्वानरलोचनानि पेतुश्शिरां सिन्द्ररिपोः पृथिव्यां ज्योतींषि मुक्तानि यथेन्द्रमार्गात् तस्मिन् हते देवरिपो त्रिशीर्षे हनूमता शक्रपराक्रमेण नेदुप्लवङ्गा प्रचचाल भूमि रक्षांस्यतो दुद्रुविरे समन्तात् हतं त्रिशिरसं दृष्ट्वा युद्धोन्मत्तं तथैव च हतौ प्रेक्ष्य दुरादर्शौ देवान्तकनरान्तकौ चुकोष परमामर्षिं मत्तो राक्षसया संयुगवः जग्राहाच्छिष्मतीं चापि गदां चर्वा सर्वायसीं तदा हेमपट्टपरिक्षिप्ताम् मांसशोणितफेनिलां विराजमानां विपुलां शत्रुशोणिततर्पिताम् संप्रदीप्ताग्रं रक्तमाल्यविभूषिताम् ऐरावत महापद्म सार्वभौम भयावहाम् गदाय मादाय संक्रुद्धो मत्तो राक्षसपुङ्गवः हरीन् समभिदुद्राव युगान्ताग्निरिव ज्वलन् अयर्षभ समुत्पत्य वानरो रावणानुजं मत्तानीकमुपागम्य तस्थौ वस्याग्रतो बली तं पुरस्तास्थितं दृष्ट्वा वानरं पर्वतोपमम् आजगानोरसि क्रुद्धो गदया वज्रकल्पया सतयाभिहस्तेन गदया वानरर्षभः भिन्नवक्षा समाधूतः शुश्रावरुधिरं बहु सम्प्राप्य विराट् संज्ञान् वृषभो वानरेश्वरः ससम्प्राप्य चिरात् संज्ञां वृषभो वानरेश्वरः क्रुद्धो विस्फुरमाणौष्टो महापार्श्वमुदैक्षत स वेगवान् वेगवदम्बु वदभ्युपेत्य तं राक्षसं वानरवीरमुख्यः संवर्त्य मुष्टिं सहसा जगान बाह्वन्तरे शैलनिकाशरूपः सकृत्तमूलः सहसेव वृक्षः क्षितौ पपात शतयो क्षिताङ्गः क्षतजोक्षिताङ्गः तां चास्य घोरां यमदण्डकल्पां गदां प्रगृह्याशु तदाननाद मुहूर्तमासीत् स गतासु कल्पः प्रत्यागतात्मा सहसा सुरारिः उत्पत्य सन्ध्या ब्रसमानवर्णस् तं वारि राजात्मजमाजगान समूर्च्छितो भूमितले पपात मुहूर्तमुत्पत्य पुनः संसंज्ञः तामेव तस्मात् तस्याद्रिवराक्ष रात्रिक कल्पां गदां समाविद्य जगान सख्ये सा तस्य रौद्रा समुपेत्य देहं रौद्रस्य देवाद्वर विप्रशात्रोः बिभेदवक्षशतजं च भूरि शुश्रावदात्वम्ब इवाद्रिराजः अभिदुद्राव वेगेन गदां तस्य महात्मनः तां गृहीत्वा गदां भीमामाविद्य
च पुनः पुनः अमन्ता मत्तानीकम् आत्मा स जगानरणमूर्धनि स्वया गदया भग्नो विशीर्ण दश निक्षणः नेपपात तदा मत्तो वज्राहतैवाचल निशीर्ण नयनो भूमौ गतसत्त्वो गदायुषः गतायुषः पतिते राक्षसे तस्मिन् विद्रुतं राक्षसं बलम् उन्मत्तस्तु तदा दृष्ट्वा गतासुं भ्रातरं रणे चुकोपपरमक्रुद्धः प्रलयाग्निसमद्युतिः ततः समादाय गदां स वीरो वित्रासयन् वानरसैन्यमुग्रं दुद्रावेगेण तु सैन्यमध्ये दहन्यथा वह्निरतिप्रचण्डः आपतन्तं तदा दृष्ट्वा राक्षसं भीमविक्रमं शैलमादाय दुद्राव गवाक्षः पर्वतोपमः जिगांसु राक्षसं भीमं तं शैलेन महाबलः आपतन्तं तदा दृष्ट्वा उन्मत्तोऽपि महागिरिं चिच्छेदगदया वीरः शतदा तत्र संयुगे चूर्णीकृतं गिरिं दृष्ट्वा राक्षसा कपिकुञ्जरः विस्मितोऽभून् महाबाहुर्जगर्ज च मुहुर्मुहुः उन्मत्तस्तु सुसंक्रुद्धो ज्वलन्तं राक्षसोत्तमः गदामादाय वेगेन कपे वक्षस्य ताडयत् सतया गदया वीरस्ताडितः कपिकुञ्जरः पपात भूमौ निःसंज्ञः शुश्रावरुधिरं बहु पुनः संज्ञा मतास्ताय वानरः स समुत्थितः तलेन ताडयामास ततस्तस्य शिरः कपिः तेन प्रताडितो वीरो राक्षसः पर्वतोपमः तनयनो निपपात महीतले शुश्रावरुधिरं सोष्णं गता सुश्वत्ततोऽभवत् तस्मिन् हते भ्रातरि रावणस्य तन्नैरुतानां बलमर्णवाभम् त्यक्तायुधं केवल जीवितार्थं दुद्राव भिन्नार्णवसन्निकाशम् इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे सप्ततितमः सर्गः।